येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टिपसङ्ख्यानवति शुद्धगण विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम व्याकरणस्य शरीरं शास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। गतकक्षायाम् अस्माभिः किं किं दृष्टम् इति चेत् अस्य शास्त्रस्य अनुबन्धचतुष्टयं दृष्टम्। अस्य ग्रन्थस्य अनुबन्धचतुष्टयरूपं तत् प्रकरणम् अस्माभिः दृष्टम्। इदानीं ग्रन्थस्य आदिमं वाक्यम् अनुबन्धकरणानन्तरम् इदानीम् आदिमं वाक्यं किमस्ति इति चेत् अथ शब्दानुशासनम् इति अस्ति। अथ शब्दानुशासनम् इत्यतः ग्रन्थकारः स्वीयं ग्रन्थम् आरभति। अथ शब्दानुशासनम् इति वदन् किं निरूपयति अथवा किं वक्तुम् अत्र इच्छति, विवक्षा का अस्ति ग्रन्थकारस्य इति चेत् शब्दानाम् अनुशासनम् अथ क्रियते, अथ प्रारभते मया इति ग्रन्थकारस्य आशयः। शब्दानुशासनम् इत्युक्ते अत्र प्रारम्भणं शब्दानुशासनस्य प्रारम्भः भवति इति कथं ज्ञायते। अथ शब्दानुशासनम् इत्युक्ते शब्दानुशासनम् इतः आरभ्यते मया इत्यर्थः। अथ शब्दानुशासनम् आरभते अथवा अथ शब्दानुशासनप्रारम्भः इति समाप्तिः इति एवं कृत्वा आरम्भसमाप्ति इत्यादीनां शब्दानाम् अनुच्चारणेनापि प्रारम्भार्थस्य द्योतनं कथं भवति। अत्र अस्य केवलस्य श्रवणमात्रेण अथ शब्दानुशासनम् इति अत्र अथ शब्दानुशासनम् इति पदद्वयस्य श्रवणमात्रेण प्रारम्भार्थः कथं भासते बुद्धौ इति काचित् शङ्का वर्तते। अथ शब्दानुशासनम् इत्यस्य शब्दानुशासनप्रारम्भः इत्यर्थः। कथम् अत्र इति चेत् अत्र भाषासु अयं क्रमः वर्तते। किमिति चेत् अत्र यदि कश्चित् शब्दः उच्चार्यते, शब्दस्य उच्चारणेन किं भवति, अर्थस्य प्रतिपत्तिर्भवति बुद्धौ। शब्दस्तावत् मुखाद् उच्चार्यते, उच्चारितेन शब्देन बुद्धौ कश्चन पदार्थस्य कस्यचित् पदार्थस्य भासो भवति, भानं भवति तत्र बुद्धौ। स यद् भानं भवति, यद् भासते स पदार्थः, स वाच्यो अर्थः। यः उच्चार्यते स वाचकः शब्दः, शब्दः वाचको भवति, अर्थः अथवा पदार्थः तस्य वाच्यो अर्थः भवति। एवं वाच्यवाचकभावसम्बन्धः पदस्य पदार्थयोर्मध्ये भवति इति सिद्धान्तः भवद्भिः सर्वैरपि ज्ञातपूर्वः एव। एवं स्थिते किं सर्वेपि शब्दाः वाचकाः वा इति चेत् न। क्वचित् शब्दाः वाचकाः, क्वचित् द्योतकाः इति कश्चन सिद्धान्तो वर्तते। द्योतकः इत्युक्ते कः अर्थः इति चेत् अर्थः तत्र अस्त्येव, परं स एव अर्थः अत्र विवक्षितः इति द्योतनार्थं कश्चन प्रयत्नः अपेक्षितो भवति, तत्र शब्दप्रयोगः क्रियते। उदाहरणार्थं यदि प्रकोष्ठे सर्वेपि पदार्थाः तत्तत् स्थाने स्थिताः सन्ति, परं तत्र प्रदीपस्य अभावे ते सर्वेपि पदार्थाः न भासन्ते। यदा प्रदीपः प्रज्वालितो भवति तदा ते पदार्थाः तत्तत् स्थाने ते भासन्ते, प्रकाशतां यान्ति। एवमेव अर्थः तत्र अस्ति, परं तस्य अर्थस्य द्योतनार्थं कश्चन यत्नः अपेक्षितः भवति। तादृशेषु स्थलेषु शब्दः, उच्चार्यमाणः शब्दः तमर्थं द्योतयति। केवलं शब्दानुशासनम् इति शब्दस्य उच्चारणमात्रेण तत्र अन्येपि अर्थाः तत्र किमुच्यते, तत्र शेषरूपेण इत्युक्ते अध्याहाररूपेण तत्र अनुशिष्यते वा। शब्दानुशासनं शब्दानुशासनस्य श्रवणं भवति, शब्दानुशासनं श्रूयते, शब्दानुशासनं विरच्यते, शब्दानुशासनम् आरभते, एवं सर्वेषां तत्र अर्थानां तत्र उपस्थितिर्भवति। परम्
अयमेव अर्थः विवक्षितः इति द्योतनार्थम् अथशब्दस्य प्रयोगो भवति। अथशब्दः उच्चार्यमाणः तमर्थं द्योतयति। हरि ओं महोदय, क्षम्यतां। प्रिया भगिनी अस्ति वा? एकनिमिषम्। एवं च अथशब्दः उच्चार्यमाणः तमर्थं प्रारभते इति अर्थं प्रारम्भार्थं द्योतयति। तावत् प्रारम्भ इत्यस्य अर्थस्य अवगतिः तावत् शब्दानुशासनम् इति शब्दस्य श्रवणमात्रेणापि भवति, परं स एव भवति इति नियमः नास्ति। अन्येपि अर्थाः तत्र समाविष्टाः भवन्ति, परम् अत्र प्रारम्भार्थः एव विवक्षितः, न तु अन्ये अर्थाः इति तस्य अन्येषाम् अर्थानां वारणार्थं प्रारम्भ इति अर्थस्य उद्भूततया भानार्थं च अथशब्दस्य प्रयोगं करोति। अथशब्दानुशासनम्, अतः उत्तमया। अथशब्दः अधिकारार्थद्योतकः न तु वाचकः। शब्दानुशासनम् इति एतावति उच्यमाने न ज्ञायते किं शब्दानुशासनम् आरभते वा विरच्यते वा इति। अथशब्दे तु पुनः उच्यमाने अर्थान्तरव्यवच्छेदेन, अर्थान्तरस्य व्यवच्छेदेन अन्यः अर्थः न, अपि तु अयमेव अर्थः, प्रारम्भरूपो अर्थः अत्र विवक्षितः केवलः इति प्रस्तूयते इत्येषु अर्थः निश्चीयते। अथशब्दस्य किमर्थं प्रयोगः केवलं शब्दानुशासनम् इति शब्दमात्रेण इति एकेनैव शब्देन स अर्थः गम्यते खलु इति चेत् स अर्थः यद्यपि गम्यते, अवगम्यते, परन्तु स एव अर्थः अवगम्यते इति नियमः नास्ति। अथशब्दे तु प्रयुज्यमाने स एव अर्थः निश्चीयते इति अथशब्दस्य महिमा। अथशब्दानुशासनम् इत्यस्य अनन्तरम् अनुशासनम् इति अस्ति। शब्दानुशासनम्, अनुशासनशब्दस्य को अर्थः? अनुशिष्यन्ते। अनुशासनम् इत्यस्य अनुशिष्यन्ते, संस्क्रियन्ते, व्युत्पाद्यन्ते अनेन शब्दाः इति अनुशासनम्। अनुपूर्वस्य शास् इति धातोः लिट् इति प्रत्ययः क्रियते। कस्मिन् कारके? करणे कारके। अनुशिष्यन्ते अनेन शब्दाः इति शब्दानाम् अनुशासनम्, शब्दानुशासनम् इति क्रियते। शब्दानाम् अनुशासनम्, अनुशासनम् इत्यत्र अनुपूर्वस्य शासेः लिट् प्रत्यये कृते, लिट् इत्यस्य अनुरूपे जाते, तदनन्तरं शासनम्, अनुशासनम्, अनुशासनम् इति भवति। अनुशासनम् इति इदानीं कृदन्तं पदं। कृद्योगे शब्दानाम् अनुशासनं, शब्दान् अनुशास्ति, अत्र शब्दान् अनुशास्ति, अतः शब्दान् इत्यत्र कर्मणि कारके, शासनम् इति अत्र कृदन्तमस्ति इति कारणेन, कृदन्तं पदमस्ति इति कारणेन कर्मणि योगे द्वितीया विभक्तिर्भवति। शब्दानाम् अनुशासनं कर्मणि योगे द्वितीया प्राप्ता, तत्र तं वारयित्वा षष्ठी विभक्तिर्भवति, क्षम्यतां, द्वितीया योगे कर्मणि षष्ठी विभक्तिर्भवति। शब्दानाम् अनुशासनम् इति शब्दानुशासनम् इत्युक्ते। एवं च शब्दविषयकम् अनुशासनम् इत्यर्थः। शब्दविषयकम् अनुशासनम् अत्र क्रियते। इदानीम् अनुशासनम् इति शब्दम् इतोपि किञ्चित् सम्यक् तत्र जिज्ञासा भवति। अनुशासनम् इति शब्दस्य को अर्थः इति सम्यक् परिशीलयामः। किम् अनुशासनम्? अनुशासनम् इत्यस्य अनुपूर्वस्य शासेः विविच्य ज्ञापनम् अर्थः। विविच्य ज्ञापनम् इत्यस्य को अर्थः? यत् संकीर्णं भवति तस्य विभागपूर्वकं यद् ज्ञापनं भवति तत् विविच्य ज्ञापनं, तदत्र अनुपूर्वस्य शासेः अर्थः। शासनं करोति राजा शास्ति इत्यत्र शासनम् इत्यस्य, तत्र शास्ति इत्यस्य शासधातोः को अर्थः? तत्र राजकरणम् इत्यर्थः। परन्तु अनुपूर्वस्य शासेः अत्र विविच्य ज्ञापनम् इत्यपि अर्थो भवति। यथा अक्षेत्रवित् क्षेत्रविदं हि अप्राट्। क्षेत्रं न जानाति, एकं क्षेत्रमस्ति, चिन्तयामः बेङ्गलूरुनगरम् इति कश्चित् नगरमस्ति, तत्र गन्तव्यं कथं गन्तव्यं, केन मार्गेण गन्तव्यम् इति मार्गस्य कस्यचित् पुरुषस्य मार्गावगतिः नास्ति। सः यङ्कमपि पृच्छति बेङ्गलूरुनगरं कथं गन्तव्यम् इति। सः वदति एवमेवं गन्तव्यं। तत् श्रुत्वा सः किं वदति? इदानीम् अहं क्षेत्रविदा अनुशिष्टोऽस्मि। सप्रैति क्षेत्रविदा अहम् अनुशिष्टः। अनुशिष्टः इत्युक्ते को अर्थः? अनेन मार्गेण गन्तव्यम्, अत्र चतुष्पथम् आयाति, तत्र तस्मिन् मार्गे तत्र
दक्षिणो दक्षिण हस्तदक्षिणो गृहीतव्यः, हस्तवामो गृहीतव्यः, अस्मिन् अमुष्मिन् मार्ग अमुष्मिन् सन्दर्भे दक्षिणमार्गः गन्तव्यः, एवमेवं कृत्वा सः अनुशास्ति, नाम विविच्य ज्ञापयति, अयं प्रशस्तो मार्गः, अयम् अप्रशस्तो मार्गः इत्यादि रूपेण। एवं च अनुशिष्टः क्षेत्रविदा इति वदन् अनुशिष्टः अनुपूर्वक शासधातोः प्रयोगं करोति। अनुशिष्टः शासधातोः प्रयोगः कस्मिन् अर्थे अत्र वाक्ये इति चेत् विविच्य ज्ञापनम् इत्यस्मिन् अर्थे प्रयुक्तः। तादृशः एव अत्रापि विविच्य ज्ञापनार्थकः शासधातुः, अनुपूर्वकः शासधातुः अत्र गृहीतः, अत्र सम्मतः इति। अनन्तरम् अत्र किम् अनुशासनम्? अनुशासनम् इत्यत्र ल्युट् प्रत्ययः वर्तते। स ल्युट् प्रत्ययः यथा पूर्वं मया उक्तं, ल्युट् प्रत्ययः सामान्यतः कस्मिन् अर्थे भवति? भावसाधनो भवति। करणं, हसनं, गमनम् इति सर्वत्र यदा यदा ल्युट् प्रत्ययान्तं शब्दं वयं पश्यामः, तत्र सर्वत्र क्रियारूपो अर्थः कश्चित् भासते बुद्धौ। परं सर्वदा तथा अस्ति इति वा इति चेत् न। क्वचित् करणाधिकरणयोश्च इति सूत्रं वर्तते। करणे च अधिकरणे च तावत् ल्युट् प्रत्ययस्य दर्शनं भवति। नपुंसके भावेक्तः ल्युट् च इति सूत्रक्रमः। नपुंसके भावे क्तप्रत्ययो भवति, तदनन्तरं ल्युट् प्रत्ययश्च भवति नपुंसकभावे। तदनन्तरं द्वित्रिसूत्रानन्तरं तत्र करणाधिकरणयोश्च इत्यपि सूत्रं वर्तते। तृतीयाध्यायस्य तृतीये पादे इदं सूत्रं, करणाधिकरणयोश्च इति सूत्रं। करणे च अधिकरणे च ल्युट् प्रत्ययो भवति इति सूत्रस्य अर्थः। एवम् अनुशिष्यन्ते अनेन शब्दाः इति करणसाधनः अनुशासनशब्दः। अनुशासनम् इत्यस्य शास्त्रम् इत्यर्थो भवति। इदानीम् अनुशिष्यन्ते अनेन सूत्रक्रमेण किं भवति? अनेन शास्त्रेण शब्दाः अनुशिष्यन्ते इति। अनुशासनम् इत्यस्य को अर्थः? शास्त्रम् इत्यर्थो भवति। शब्दविषयकं शास्त्रम् इत्यर्थः। शब्दानुशासनम्, अनुशासनम् इत्यस्य को अर्थः? शास्त्रम्। शास्त्रम् अथवा शब्दानुशासनम् इत्यस्य को अर्थः? शब्दविषयकं शास्त्रम् इत्यर्थो भवति। इदानीं शब्दानुशासनम् इति उच्यते। शब्दानुशासनम् इत्यत्र शब्दानाम् अनुशासनम् इति षष्ठीसमासः क्रियते। शब्दानाम् अनुशासनं, शब्दानुशासनम्। अत्र कर्मणिकारके षष्ठीविभक्तिर्भवति। कर्मणिकारके षष्ठीविभक्तिः केन सूत्रेण भवति? कर्तृकर्मणोः कृति इति सूत्रेण। कर्तरि कर्मणि च कृद्योगे षष्ठीविभक्तिर्भवति इति सूत्रस्य अर्थः। अत्र कृद्योगः इत्युक्ते शासनम् इति कृत्प्रत्ययान्तयोगः, कृदन्तशब्दस्य योगः भवति। तद्योगे यत् कर्मकारकं वर्तते तस्मिन् कारके षष्ठीविभक्तिर्भवति, कर्मणि षष्ठी। शब्दानाम् अनुशासनम् इति शब्दानुशासनम्। अत्र कश्चन विचारः क्रियते। अत्र कः शब्दान् अनुशास्ति? आचार्यः शब्दान् अनुशास्ति। आचार्यः शब्दानाम् अनुशासनं करोति इति वाक्यं स्यात्। अत्र आचार्यस्य अभावे कर्मणिकारके शब्दानाम् इत्यत्र द्वितीयायाः प्राप्ते द्वितीयायां प्राप्तायां किं भवति? षष्ठीविभक्तेः विधानं भवति। यदि सम्यक् पश्यामः, सम्यक् परिशीलयामश्चेत् अथ शब्दानुशासनम् आचार्येण इति भवेत्। अथ शब्दानुशासनम् आचार्येण इति भवेत्। अथ शब्दानुशासनम् आचार्येण इति भवितुं शक्यते वा? किमर्थम् इति चेत् शब्दान् अनुशास्ति इति शब्दानाम् अनुशासनम्, अनुशास्ति इत्यस्य अभावे अनुशासनम् इति कृतम्। अनुशास्ति इति तिङन्तप्रयोगे सत्त्वे तत्र अनुशासनम् इति कृदन्तप्रयोगः कृतः। तत्र कर्म किमस्ति? कर्मपदं किमस्ति? शब्दपदं। शब्द इति पदं कर्मकारकयुक्तमस्ति। अस्य कर्ता कः? अनुशासनक्रियायाः कर्ता कः अस्ति इति चेत् आचार्यः। आचार्यः शब्दान् अनुशास्ति इति वाक्यं। तस्य अनुशास्ति इत्यस्य तिङन्तस्य स्थाने अनुशासनम् इति कृदन्तं स्थापयन्तु। तत्र किं भवति? कर्मणिकारके षष्ठीविभक्तिर्भवति, कर्तरि च कारके षष्ठीविभक्तिः प्राप्नोति।
कर्तरि कर्मणि च कृद्योगे षष्ठी विभक्तिर्भवति। कर्तृकर्मणोः कृति इति सूत्रम्। कर्तरि च कारके कर्मणि च कारके कृद्योगे षष्ठी विभक्तिर्भवति इति सूत्रम्। यदि उभयम् एकत्रैव अस्ति, कर्ता अपि अस्ति, कर्मवाचकं पदमपि अस्ति, तदनन्तरं कृद्योगञ्च अस्ति चेत् तत्र किं कर्तरि अपि षष्ठी विभक्तिर्भवति वा, कर्मणि अपि षष्ठी विभक्तिर्भवति वा, अथवा उभयत्र षष्ठी विभक्तिर्भवति वा, अथवा एकतरस्य स्थाने षष्ठी विभक्तिर्भवति वा इति प्रश्ने कृते उभयप्राप्तौ कर्मणि इति सूत्रं वर्तते। उभयप्राप्तौ सति कृदन्तप्रयोगे सति तत्र यदि उभयप्राप्तिर् नाम कर्तरि अपि षष्ठी प्राप्नोति, कर्मणि अपि च षष्ठी प्राप्नोति इति यदि कश्चन सन्देहश्चेत् भवति, तत्र कुत्र षष्ठी विभक्तिः कार्या इति चेत् कर्मणि एव षष्ठी विभक्तिः कार्या, न तु कर्तरि। आचार्येण शब्दानाम् अनुशासनम् इति वाक्यं भवति, न तु आचार्यस्य शब्दानाम् अनुशासनम् इति भवति। यदि केवलं कर्मपदस्य अभावे वाक्यं पश्यामश्चेत् आचार्यस्य शब्दानुशासनम् इत्यस्य वाक्यस्य को अर्थः भवति, अथवा आचार्यस्य अनुशासनम् इति शब्दस्य इति वाक्यस्य को अर्थः भवति, आचार्यकर्तृकेण अनुशासनम् इत्यर्थो भवति। आचार्यकर्तृकम् अनुशासनम् इति आचार्यस्य अनुशासनम् इति भवति। आचार्यशब्द अभावे केवलं कर्मपदस्य न्यासेन किं भवति, कर्म शब्दानाम् अनुशासनं, शब्दविषयकम् अनुशासनम् इत्यर्थो भवति। यदि उभयं भवति, आचार्यपदमपि अस्ति, शब्द इति पदमपि अस्ति, एवं स्थिते कुत्र षष्ठीविभक्तिः कार्या इति चेत् उभयप्राप्तौ कर्मणि इति, कर्मणि एव षष्ठीविभक्तिः भवति। तदा किम् इति चेत् तादृशायाः षष्ठेः समासः नैव भवति इति सूत्रनियमो वर्तते। कर्मणि च इति सूत्रं वर्तते। कर्मणि योगे षष्ठी विभक्तिः या अस्ति, कर्तृकर्मणोः कृते उभयप्राप्तौ कर्मणि इति सूत्रेण यदि कर्मणि कारके षष्ठी विभक्तिश्चेत् भवति, तर्हि तत्र षष्ठी विभक्त्यन्तस्य पदस्य अन्येन पदेन सह समासः नैव भवति इति कश्चन समासनिषेधकं सूत्रं वर्तते। तेन किं भवति, शब्दानुशासनम् इति नैव भवति, शब्दानाम् अनुशासनम् इति पृथक् एव भवेत् इति कश्चन आक्षेपो अत्र प्रादुर्भवति। आचार्येण शब्दानाम् अनुशासनम् इति एवं वाक्यं स्यात्, न तु शब्दानुशासनम् इति समस्तं पदम् इति आक्षेपस्य तत्र अभिप्रायः। अतः उच्यते अत्र किमिति चेत् आचार्यपदस्य अभावे यदि कर्तृवाचकं पदं यदि वाक्ये नास्ति चेत् तत्र अध्याहृते अत्र शब्दानुशासनम् इत्यस्य अध्याहाररूपेण कर्तृन्तं पदं वर्तते अत्र, न तु साक्षात् उच्चारितं पदम् आचार्य इति पदम्। अतः अध्याहारस्थलेषु अध्याहृतेषु वाक्येषु एतादृशेषु तावत् उभयप्राप्तौ कर्मणि इति सूत्रं नैव प्रवर्तते इति नियमः वर्तते। एवं च अध्याहृतेषु वाक्येषु तत्र यद्यपि उभयप्राप्तौ कर्मणि इति सूत्रस्य विषयो भवति, तथापि तत् सूत्रं न सञ्चरति। कुत्र सञ्चरति तर्हि, यस्मिन् वाक्ये उभयं विवक्षितं भवति, यस्मिन् वाक्ये कर्तरि अपि षष्ठी विभक्तिः भवति, कर्तृपदमपि अस्ति, कर्मपदमपि अस्ति, तत्र उभयप्राप्तौ कर्मणि इति सूत्रं प्रवर्तते, न तु अन्यथा। यत्र एतादृशस्थलेषु यत्र षष्ठी विभक्तिर्भवति सा एव निषिध्यते। अत्र तावत् कर्तृपदस्य प्रयोगाभावात् केवलं कर्मपदस्यैव सत्वात् कर्तृकर्मणोः कृते इति सूत्रं प्रवर्तते, न तु उभयप्राप्तौ कर्मणि इति सूत्रम्। एतत् सर्वम् अग्रेपि चर्च्यते, एतत् सर्वं न्यासेपि पदमञ्जर्यामपि सर्वं विवक्षितं, तत्सर्वम् उक्तमस्ति। तत् संक्षेपेण हिन्दीभाषायां यदि कश्चित् अपेक्षितश्चेत् वदन्तु, अहं हिन्दीभाषायामपि वदामि, यदि अवगतिः न स्यात् इति चेत्। हिन्दीभाषायां वदामि वा, अवगतं वा अत्र? अवगतम् इति मन्ये। हाँ, ये पहला जो वाक्य अक्षेत्रविद क्षेत्रविदम ह्यप्राट सब हाँ, रैति क्षेत्रविद अनिशिष्ट है, उसका मतलब मुझे समझ में नहीं आया पहला। जी जी, अक्षेत्रविद जो क्षेत्र को नहीं जानता था, जो कोई क्षेत्र है जिसके बारे में जिनको जानकारी नहीं है, वह जो क्षेत्रविद है, जो क्षेत्र को जानता है,
उससे पूछता है, अप्राट प्रश्न करता है कि मेरे को उस क्षेत्र को जाना है, उस क्षेत्र के पास जाना है, मेरे को आप क्षेत्र का मार्गदर्शन कीजिए। जो क्षेत्रविद था, जो क्षेत्र को जानता था, उन्होंने कह दिया कि देखो ऐसे ऐसे जाना है, आप इस अमुष्मिन मार्गे इस आप दाएं मुड़ लीजिए, इस मार्ग में आप बाएं जाइए, ऐसे ऐसे करके उन्होंने उस क्षेत्र का परिचय दे दिया। तो परिचय प्राप्त हुआ जो व्यक्ति है, जिसको पूर्व पहले जानकारी नहीं थी, जिन्होंने जानकारी हासिल कर ली, उसके बाद उसने क्या कहा कि हाँ, मैंने क्षेत्रविद के द्वारा मैं अनुशिष्ट हूँ। सब प्रैति क्षेत्रविदा अहम अनुशिष्टः। हाँ, क्षेत्रविद के द्वारा मेरे को अब जानकारी प्राप्त हुई है। तो वो अनुशासन, अनुशिष्ट शब्द कहता है अपने ऊपर, मैं अनुशिष्ट हूँ। अनुशिष्ट का मतलब क्या है? मैं विविच्य, विवेचना पूर्वक मेरे को ज्ञापित कर दिया गया है, मेरे को ये सारी बातें जो है मेरे को समझा दिया गया है। तो ये अनुशिष्ट शब्द जो है अनुपूर्वक शास धातु से, वो आप विविच्य ज्ञापनम, ये अर्थ भी वहां पर शास धातु का एक अर्थ ये भी है। और यहाँ जो शब्दानुशासनम जो है, आप शब्दानुशासनम इस शब्द के बारे में आप थोड़ा सा कुलंकुश रूप से आप देखेंगे तो ये शब्दानुशासनम में जो समास हुआ है, वो समास है, वो षष्ठी तत्पुरुष समास है। शब्दानाम अनुशासनम, शब्दानुशासनम। शब्दानाम ये जो है ये ल्युडंत कृदंत है, ल्युट प्रत्ययान्त एक कृदंत शब्द है अनुशासनम। कृदंत के शब्द के योग में कर्मकारक जो शब्द होगा उसमें षष्ठी विभक्ति होती है। जैसे शब्दानाम अनुशासनम, वैसे तो वहां कर्मकारक है शब्दान, शब्दान अनुशास्ति, शब्दों का विविध ज्ञापन करता है, तो शब्दान अनुशास्ति ये होना चाहिए था। तो अनुशास्ति की जगह हमने कर दिया अनुशासनम, ल्युडंत, हाँ, यानी वो कृदंत कर दिया हमने। तो शब्दान के जो द्वितीय विभक्ति के प्रसंग में हमने षष्ठी विभक्ति का प्रयोग करना चाहिए। सूत्र का नियम है, सूत्रकार का एक नियम है। सूत्रकार कहते हैं कर्तृकर्मणोः कृति, कर्तरि योगे कर्मणि च योगे, सॉरी कृद्योगे कर्तरि कर्मणि च कारके षष्ठी विभक्तिर्भवति। कृदंत के योग में कर्तृकारक अथवा कर्मकारक कोई अगर शब्द है तो उसमें षष्ठी विभक्ति करनी चाहिए। वैसे तो क्या वहां पर क्या किसकी प्राप्ति थी? कर्मकारक में द्वितीय विभक्ति की प्राप्ति थी, कर्तृकारक में तृतीया की, है ना। तृतीय विभक्ति कर्तृकारक में होता था और होती थी, और वो द्वितीय विभक्ति कर्मकारक में। तो उन दोनों के प्रसंग में हमने उन दोनों को हटाकर षष्ठी विभक्ति करनी है। ये शास्त्रकार का एक वचन है, कर्तृकर्मणोः कृति। तो शब्दानाम अनुशासनम कर दिया, शब्दान अनुशासनम होना चाहिए था, तो हमने शब्दानाम अनुशासनम कर दिया। तो शब्दानाम अनुशासनम ये सुनते ही वहां षष्ठी समास सहज रूप से प्राप्त हो गया, शब्दानुशासनम ये हो गया। इसके ऊपर आक्षेप करते हैं कि देखिए यहाँ इस शब्दानुशासनम, ये जो अनुशासन क्रिया जो है, इस क्रिया को करने वाले कौन है? वो है आचार्य। आचार्य जो है शब्दों का अनुशासन करते हैं। आचार्य शब्दान अनुशास्ति, ये होता है। तो आचार्य शब्द का यहाँ पर प्रयोग नहीं है, परंतु उनका तात्पर्य तो जरूर है। यहाँ शब्द ये जो कर्मकारक वाला शब्द भी है, तो इन दोनों के प्राप्त दोनों ही शब्द ऐसे हैं, कर्तकारक, एक कर्तकारक विशिष्ट एक शब्द भी है और कर्मकारक शब्द भी है, और अनुशासनम ये ल्युडंत शब्द भी है। तो कर्तृकर्मणोः कृति जो सूत्र था, उस सूत्र का अर्थ ये था कि जब हम ल्युडंत शब्द यानी कृदंत शब्द का प्रयोग करेंगे, उसके योग में जो कर्तृकारक होगा या फिर कर्मकारक होगा, उन दोनों में षष्ठी विभक्ति होती है। तो इस वाक्य में कर्ता भी है आचार्य और कर्म भी है शब्द और ल्युडंत शब्द कृदंत शब्द है अनुशासनम। तो अनुशासन के योग में दोनों ही शब्दों के साथ षष्ठी विभक्ति की प्राप्ति होने लगी। तो आचार्यस्य शब्दानाम अनुशासनम ऐसे वाक्य होने लगा, जो कि इष्ट नहीं है। हाँ, तो हमें चाहिए कि आचार्येण शब्दानाम अनुशासनम, ये वाक्य जो है वो अभीष्ट है। परंतु अनिष्ट प्रसंग क्या होने लगेगा? आचार्यस्य शब्दानाम अनुशासनम, ये होने लगेगा। तो इसको वारण करने के लिए सूत्रकार स्वयं एक और सूत्र रचना करते हैं, सूत्र की रचना करते हैं। वो क्या है? उभय प्राप्तो कर्मणि, दोनों की प्राप्ति अगर एक साथ हो जाए, एक कृदंत के योग में दो शब्दों के साथ, कर्तृकारक और कर्मकारक दोनों के साथ यदि एक साथ षष्ठी विभक्ति की प्राप्ति हो जाए, तो वहां पर नियम करते हैं कि बस
कर्म कारक में ही षष्ठी हो, कर्तृ कारक में षष्ठी ना हो। उभय प्राप्तो कर्मणि, ये सूत्र का अर्थ है। उभय प्राप्तो कर्मणि एव षष्ठी न तो कर्तरि। तो उससे हमने क्या कर दिया, आचार्य शब्द से षष्ठी विभक्ति को हमने योजन नहीं की, हमने वहां पर तृतीय विभक्ति की ही योजन की। तो हमने आचार्येण उसको वैसे ही रखा, फिर शब्दानाम जो शब्दान था उसको द्वितीय विभक्ति को हटाकर हमने षष्ठी करके शब्दान के स्थान में शब्दानाम कर दिया। अनुशासनम, आचार्येण शब्दानाम अनुशासनम, ये जो है सारी ठीक बात है। परंतु ये जो षष्ठी है, जो उभय प्राप्तो कर्मणि सूत्र से नियम पूर्वक कर्म कारक में ही षष्ठी होगी। तो इस रूप से हमने जो षष्ठी हमने विधान किया है, इस षष्ठी विभक्ति का समास नहीं होता है। एक और विशेष है यहाँ, दूसरी हर जगह षष्ठी विभक्ति अंत का समास हो जाता है। जैसे राज्ञः पुरुषः, राजपुरुषः, यहाँ पर षष्ठी जो है संबंध विशेष में हुई है तो वो उस षष्ठी विभक्ति का समास हो जाता है। परंतु ये जो विशेष कर्मकारक में कर्तृकारक कर्मकारक दोनों की प्राप्ति में कर्मकारक में ही हो, ऐसे करके जो हमने नियम पूर्वक षष्ठी को लाया है, हमने उस कारक विशिष्ट शक्ति, वो उस षष्ठी का समास जो है वो निषिद्ध है। कर्मणिचा एक सूत्र है, द्वितीय अध्याय के दूसरे पाद में एक सूत्र है कर्मणिचा। कर्मणि ऐसे करके जो षष्ठी विभक्ति का विधान हुआ हो, तो उस षष्ठी विभक्त्यंत शब्द का दूसरे सुबंतों के साथ समास नहीं होगा। अब शब्दानाम अनुशासनम, ये ऐसे अलग अलग ही रहेंगे, न तो शब्दानुशासनम ये समस्त पद होगा। तो ये एक दोष है। अथ शब्दानुशासनम, ये जो वाक्य है इसमें एक पहली आपत्ति क्या है, अथ शब्दानुशासनम ऐसे समस्त पद आप नहीं कर पाएंगे, क्योंकि आचार्य जो हैं यद्यपि वहां पर उच्चारित नहीं है, फिर भी उनकी उपस्थिति जरूर है। अध्याहार करने से अनुशासन क्रिया का जो करता है वो आचार्य है, तो उनकी यहाँ पर उपस्थिति तो जरूर है। तो आचार्य न शब्दानाम अनुशासनम, इस वाक्य में आप शब्दानाम और अनुशासन इन दोनों के साथ समास नहीं कर पाएंगे। तो ये एक निषेध सूत्र है कर्मणिचा। तो फिर उसको कैसे ठीक करें, इसका समाधान क्या होगा? तो कहते हैं कि यहाँ पर जो है हमें एक बात जरूर ध्यान में रखनी है कि उभय प्राप्तो कर्मणि सूत्र वहीं पर संचालित होता है जब दोनों ही पद, आचार्य कर्तृपद और कर्म पद, दोनों ही एक साथ प्रयोग में हो। जहां दोनों एक साथ प्रयोग में नहीं है, अध्याहार करना जो है वो अलग बात है, परंतु अगर दोनों एक साथ प्रत्यक्ष रूप में वहां पर उपस्थित हो, वहीं पर उभय प्राप्तो कर्मणि संचार होता है, उस सूत्र का संचरण होता है। यहाँ पर जो है, यहाँ हमने अध्याहार रूप से आचार्य पद को लेकर आते हैं, पर साक्षात उच्चारित नहीं है। जहां पर साक्षात उच्चारण हो वहीं पर उभय प्राप्तो कर्मणि सूत्र संचार होता है। यहाँ क्या है, केवल कर्म पद का ही उच्चारण किया है हमने, आचार्य शब्द का उच्चारण हमने नहीं किया है। अतः आचार्येण अगर ये शब्द का उच्चारण भी कर लेते तो यहाँ असमस्त पद ही होगा, शब्दानाम अनुशासनम अलग अलग होगा। परंतु क्योंकि हमने आचार्य इस शब्द का प्रयोग हमने क्योंकि नहीं किया है, तो यहाँ पर केवल कर्म कारक का ही इस्तेमाल होने के कारण उसी कारक में हमने षष्ठी करके षष्ठी समास हमने कर दिया है। उभय प्राप्त तो कर्मणि सूत्र का संचार नहीं हुआ है, तो कर्मणिचा इस सूत्र से जो निषेध होने वाला था समास, उसका यहाँ पर प्रसंग नहीं है। समझ गए? हाँ समझ। हाँ, तो सर्वैरवगतम् इति मन्ये इदानीम्। अस्तु, शब्दानाम् अनुशासनम् इति कर्मषष्ठ्या समासः। कर्मषष्ठ्या कुतः समासः इति चेत् अत्र कर्मणिच इति षष्ठी समासस्य निषेधे प्राप्ते अत्र सर्वं ज्ञापितं। किम् आचार्यशब्दस्य अभावेन अत्र कर्मणिच इति नाम उभयप्राप्तो कर्मणि इति सूत्रेण अत्र कर्मणि षष्ठी नास्ति, अतः कर्मणिच इति निषेधोऽपि नैव प्रवर्तते। एवं च शेषष्ठ्या समासो भवति इति शब्दानाम् अनुशासनम् इति सर्वं सिद्धं भवति। इदानीम् अवगतं वा? इदानीं वृत्तिकारः अनुवर्तते किमिति, अथ शब्दानुशासनम् इति उच्यते। केषां शब्दानाम् अनुशासनं भवान् करोति? शब्द इति शब्देन बहूनां शब्दानां संग्रहः अस्ति लोके। ध्वनिरूपशब्दः न तु स्फोटरूपः इति आदौ एव उक्तं मया।
अत्र अनुशासनविषयीभूतः कः इति चेत् अनुशासनविषयीभूतशब्दः तावत् सर्वे नाम ध्वनिरूपोऽपि भवति स्फोटरूपोऽपि अस्ति इति कश्चन शब्दशब्देन नाम महाभाष्ये एकः विषयः प्रस्तुतः। कोऽसौ विषयः इति चेत् येनोच्चारितेन सहस्नालाङ्गूलककुटकुरविषाणिनां सम्प्रत्ययो भवति स शब्दः इत्युक्त्वा स्फोटरूपशब्दः कश्चन वर्तते इति कश्चन सिद्धान्तो तावत् सिद्धान्ततः भाष्ये। तादृशस्य स्फोटस्य अनुशासनं न शक्यते कर्तुं। तर्हि कस्य अनुशासनं कर्तुं शक्यते इति चेत् ध्वन्यात्मकस्य शब्दस्य तावत् अनुशासनं कर्तुं शक्यते। इयं ध्वनिः कार्या इयं ध्वनिः नैव कार्या, इयं ध्वनिः अस्मिन् अर्थे साधुः, इयं ध्वनिः अस्मिन् अर्थे असाधुः इति एवं रूपेण ध्वनेः अनुशासनं कर्तुं शक्यते। ध्वनिरपि बहुविधः, ध्वनेः अपि नाम बहुविधता दृष्टा। कीदृश? स शुद्ध अशुद्ध अपभ्रंशरूप एवं रूप बहुरूप अस्ति ध्वनि। एवं च यदि पक्षीणां कलरवः भवति सः अव्यक्त वाक् भवति, व्यक्तवाक् नास्ति। इदानीं काकः कश्चित् का का इति वदति, तादृशस्य ध्वनेरपि अनुशासनं भवति वा अत्र? का का इति द्विवारोच्चारणं साधु त्रिवारोच्चारणम् असाधु इति एवं रूपेणापि तत्र अनुशासनं भवति वा इति चेत् न। अतः उच्यते केषां शब्दानाम् अनुशासनम् इति प्रष्टुराशयः। केषां शब्दानाम् अनुशासनं? प्राणिनां जन्तूनामपि यः ध्वनिः भवति तेषामपि अनुशासनं भवति वा इति चेत् न। लौकिकानां वैदिकानां च लोके विदितानां वेदे भवानां च शब्दानाम् अत्र अनुशासनं क्रियते, न तु सर्वेषां शब्दानाम् इति समाधानमपि वृत्तिकारेण उक्तं। केषां शब्दानां? लौकिकानां वैदिकानां च इति। इदानीम् अस्य उपरि कश्चन प्रश्नः भवति। कः सो प्रश्नः इति चेत् शब्दानुशासनम् इति अस्माभिः वाक्यं श्रुतम्, अथ शब्दानुशासनं। प्रश्नः किं क्रियते इति चेत् केषां शब्दानाम् इति क्रियते। इदानीं तत्पुरुषसमासः भवद्भिः सर्वैः अपि ज्ञातः एव, ज्ञातपूर्वः तत्पुरुषसमासः। तत्पुरुषसमासे कः पदार्थः प्रधानभूतो भवति? पूर्वपदो वा उत्तरपदो वा इति चेत् उत्तरपदः। उत्तरपदं तावत् प्रधानभूतं तिष्ठति। उत्तरपदस्य प्राधान्यं तत्पुरुषसमासे भवति, पूर्वपदस्य प्राधान्यम् अवीभावसमासे भवति, अन्यपदार्थस्य प्राधान्यं बहुव्रीहिसमासेषु भवति, सर्वपदानां प्राधान्यं तावत् द्वन्द्वसमासे भवति इति सर्वैः भवद्भिः ज्ञात एव। एवं च अत्र अनुशासनं शब्दानुशासनम् इत्यत्र कः समासः? तत्पुरुषसमासः। तत्पुरुषसमासे पूर्वं पदं यद्भवति तत् विशेषणरूपं वा किमपि भवति, उत्तरपदं तावत् प्राधान्यभूतं तिष्ठति। प्रधानस्य परामर्शः करणीयः, न तु पूर्वपदस्य गौणस्य। पूर्वपदं गौणं भवति, गुणरूपतां याति, उत्तरपदं तावत् भवति तत् प्रधानभूतं तिष्ठति। एवं यदि प्रश्नश्चेत् क्रियते तर्हि पूर्वपदस्य उपरि प्रश्नः नैव करणीयः, अपि तु उत्तरपदस्य प्रधानभूतस्य पदार्थस्य एव परामर्शः करणीयः। कथम् अनुशासनम् इति प्रष्टव्यं, न तु किम् अनुशासनम् अथवा केषां शब्दानाम् अनुशासनम् इति नैव करणीयम् इति प्रष्टुराशयः। अतः उच्यते समासे अपि एवं गुणभूतेषु पदार्थेषु किं शब्देन परामर्शः शक्यते वा, किं तत् साधु इति कश्चन प्रश्नः आयाति। तत्र उच्यते बुद्धौ तावत् त्रिविभागः क्रियते। समस्तपदे कृते तावत् पूर्वपदम् अप्रधानं भवति, उत्तरपदमेव प्रधानं भवति तत्पुरुषसमासे, परन्तु बुद्ध्या तेषां प्रविभागः शक्यते कर्तुम्। इदानीं राजपुरुषः इति उक्तं। राजपुरुषः अयं बालकः अथवा अयं पुरुषः अयं देवदत्तः राजपुरुषः उक्तमासीत्। राजपुरुषः इत्यत्र प्रसङ्गे राजपुरुषः अयं देवदत्तः राजपुरुषः इत्यस्य को अर्थः भवति? राजसम्बन्धी पुरुषः अयम् इति ज्ञायते। राजसम्बन्धी पुरुषः कीदृशः? स्थूलो वा कृशो वा इति कृत्वा पुरुषस्य विषये प्रश्नः कर्तुं शक्यते। कस्य राज्ञः इति नैव शक्यते कर्तुम्। अयं राजपुरुषः शोभनः, अयं राजपुरुषः आढ्यः, अयं राजपुरुषः धनिकः, अयं राजपुरुषः दरिद्रः
अयं राजपुरुषः स्थूलः कृशः एवं कृत्वा पुरुषस्य विषये कश्चन विशेषणादिकं तावत् कर्तुं शक्यते, न तु कस्य राज्ञः इति पूर्वपदं कीदृशस्य राज्ञः पुरुषः अयम् इति कर्तुं न शक्यते। शक्यते वा इति चेत् क्वचित् शक्येत। कथम् इति चेत् बुद्ध्या तस्य प्रविभागः करणीयो भवति। कस्य राज्ञः पुरुषः इति विभागः कृत्वा पदानां विभागं कृत्वा तदनन्तरम् आक्षेपः शक्यते कर्तुम्। एवं च अत्र अपि केषां शब्दानाम् इति आक्षेपति। पूर्वं किम् आक्षेपः, कथम् आक्षेपः स्यात्? अनुशासनम् इत्युच्यते। कथम् अनुशासनं, कीदृशम् अनुशासनं, कथं कृत्वा अनुशासनम् इति कृत्वा अनुशासनविषये आक्षेपः करणीयः आसीत्। परं केषां शब्दानाम् इति पूर्वपदस्य उपरि आक्षेपः क्रियते। तत् कथं? साधु वा इति चेत् तत् साधु कदा कदा सिद्ध्यति एवम् इति चेत् बुद्ध्या प्रविभागः क्रियते चेत् एतत् सर्वं सिद्ध्यति। गुणभूतानामपि शब्दानां किं शब्देन परामर्शः शक्यते कर्तुं? कदा? बुद्धौ प्रविभागेन। बुद्धिमध्ये यदा प्रविभागः क्रियते शब्दानाम् इति पृथक् कृत्वा अनुशासनम् इति पृथक् कृत्वा यदि तत्र एकैकस्य शब्दस्य अवगमनं क्रियते चेत् अवबोधः, तदा तत्र शब्दानाम् इति पृथक् कृत्वा येषां शब्दानाम् इति कर्तुं शक्यते। वाक्ये तावत् तथा कर्तुं न शक्यते। बुद्धौ प्रविभागं कृत्वा प्रष्टुं शक्यते इति वृत्तिकाराणां न्यासकाराणां तावत् तत्र अभिप्रायः वर्णितः। अत्र शब्दानाम् अनुशासनम् इत्यत्र केषां शब्दानाम् इति चेत् लौकिकानां वैदिकानां च। शब्दशब्देन किं केषां सङ्ग्रहः? सर्वेषां सङ्ग्रहो भवति वा? ध्वनिरूपस्य सर्वेषां ध्वनीनां तावत् सङ्ग्रहो भवति वा? काकादीनां अन्येषां प्राणिनामपि ध्वनीनां सङ्ग्रहः भवति वा इति चेत् तादृशानां नैव, केवलं लौकिकानां वैदिकानां च इति। लौकिकानां वैदिकानां च इत्युच्यते। लौकिकानाम् इति शब्दस्य को अर्थः इति चेत् लोके विदिताः, लौकिकाः, लोके प्रसिद्धाः इत्यर्थः। लोके प्रसिद्धाः बहवः सन्ति खलु, शुद्धाः अशुद्धाः तादृशाः बहवः सन्ति खलु चेत् साधुशब्दानाम् अत एव अनुशासनं। सर्वेषां शब्दानाम् अनुशासनं न, साधुशब्दानाम् अनुशासनम्। अतः वैदिकानां लौकिकानां च अत्र शब्दानाम् अनुशासनं क्रियते। अपशब्दानां तावत् अत्र अन्वाख्यानम् अनुशासनं नैव क्रियते इति केषां शब्दानाम् अनुशासनं तस्य वाक्यस्य अभिप्रायः। लौकिकानां वैदिकानां च इति। वेदेषु भवाः वैदिकाः अथवा वेदे विदिताः। वेदे विदिताः इति नास्ति, वेदे भवाः, वेदेषु भवाः वैदिकाः, तेषां शब्दानाम् अनुशासनं क्रियते। इदानीं प्रधानस्य अनुशासन इति शब्दस्य उपरि आक्षेपः। कथम् अनुशासनम्? इदानीम् अनुशासनम् इत्युच्यते। अनुशासनम् इत्यस्य कोऽर्थः? विविच्य ज्ञापनम् इत्यर्थः। विविच्य ज्ञापनं किं यत् क्रियते तत् कथं शक्यते? कुतः अयम् इति चेत् शब्दानुशासनम् इत्युच्यते। तत्र अनुशासनस्य प्राधान्यात् अनुशासनप्रकारः विवक्षितः, कथम् अनुशासनं करणीयम् इति। आदौ तावत् इदम् अस्माभिः तत्र बुद्धौ तावत् परामर्शः करणीयः। किमिति चेत् शब्दाः कति सन्ति इति। किं शब्दाः? साधुशब्दाः इति एकः प्रकारः, अपशब्दाः इति अपरः प्रकारः, सर्वथा अपभ्रंशाः इति अन्यः कश्चित् प्रकारः इति। एवं बहुप्रकारकाः, व्यक्तवाक् अव्यक्तवाक् इति एवं रूपेण बहुप्रकारः शब्दाः सन्ति। तादृशेषु शब्देषु सत्सु भवतु नाम काकवाशितादीनाम् अव्यक्तवाचाम् अत्र सङ्ग्रहः मास्तु। शब्दविषये ये व्यक्तवाक् भवति, व्यक्तवाक् इत्युक्ते येन उच्चारितेन अर्थस्य अवगतिः मनुष्याणां भवति, सा वाक् व्यक्तवाक् भवति। यस्याः वाचः उच्चारणेन मनुष्याणां बुद्धौ अर्थस्य भानं भवति, अर्थस्य प्रकाशो भवति, सा वाक् व्यक्तवाक् इत्युच्यते, व्यक्तावाक् इत्युच्यते। अन्या वाक् तावत् अव्यक्तावाक् इत्युच्यते। घुषिरभिशब्दने इत्यादिषु सूत्रे इति धातुसूत्रेषु अभिशब्दनम् इत्युक्ते अव्यक्तवाक् इत्यर्थः। पठव्यक्तायां वाचि, पठधातोः व्यक्तवाक् इत्यर्थः। पठति इति चेत् अर्थावगतिपूर्वकं पठति इत्यर्थः, शब्दं करोति इत्यर्थः। पठव्यक्तायां वाचि, व्यक्तं वाचं करोति इत्यर्थः।
एवं च शब्दानां विषये तावत् व्यक्तवाक् तु अस्ति, परन्तु व्यक्तवाचां मध्ये तावत् अपशब्दाः अपि सन्ति, साधुशब्दाः अपि सन्ति। उदाहरणार्थं गौः इति साधुशब्दः, परन्तु गावि, गोणि, गोता, गोपोतलिका एते तावत् अपशब्दाः अथवा अपभ्रंशाः। परन्तु उभयत्रापि अर्थस्यावगतौ भेदः नास्ति। गौः इत्युच्यमाने अपि यस्य पदार्थस्य भानं भवति स एव पदार्थः गावि, गोणि, गोता, गोपोतलिका एतेषु शब्देषु उच्चार्यमाणेषु अपि भवति। एवं च बुद्धौ प्रतिभासमानः पदार्थः भिन्नः न भवति, परन्तु उच्चार्यमाणशब्दः भिद्यते। एवं स्थिति अर्थावगतिः साधुशब्देनापि भवति, अपशब्देनापि भवति। अत्र केषां संग्रहः क्रियते? साधुशब्दानां संग्रहः क्रियते, साधुशब्दानाम् अन्वाख्यानं क्रियते, अपशब्दानां तावत् अन्वाख्यानं नैव क्रियते इति सिद्धान्तः। भाष्ये तावत् साधुशब्दानां क्रियते संग्रहः, न तु अपशब्दानाख्यानम् इति उक्तं तत्र। स एव सिद्धान्तः अत्र। तर्हि यदि साधुशब्दानाम् अन्वाख्यानं क्रियते तस्य अथवा अनुशासनं क्रियते, कथम् अनुशासनं करणीयम् इति चेत् साधुशब्दानां पाठः करणीयः। एते शब्दाः साधवः, गौः इति शब्दः साधु, पठति इति शब्दः साधु, लिखति इति शब्दः साधु, द्विवचने अर्थे पठतः अथवा लिखतः इति एते शब्दाः साधवः, बहुवचनार्थे बहुवचनान्ताः शब्दाः साधवः। एवं कृत्वा सर्वेषां साधुशब्दानां पाठः, प्रतिपदपाठः करणीयः। शब्दम् उच्चार्य, यथा तत्र अमरकोशादिषु एकैकं शब्दम् उच्चारयति, अयं शब्दः अस्मिन् अर्थे, अयं शब्दः अस्मिन् अर्थे वाचकः इति कृत्वा तत्र शब्दानाम् एकैकशः तत्र निरूपणं क्रियते अमरकोशादिषु। एवं रूपेण अत्र अनुशासनं क्रियते वा इति चेत् तदपि अशक्यम् इत्यर्थः। तस्य अभिप्रायः कः इति चेत् शब्दानाम् आनन्त्यात्, अनन्ता वै शब्दाः, अनन्ता वै वेदाः इति यथा अस्ति तथा अनन्ता वै शब्दाः। शब्दाः तावत् अनन्ताः सन्ति, विपुलाः सन्ति। सर्वेषां शब्दानाम् अवगतिः नैव शक्यते कर्तुम्। तत्र महाभाष्यं चेत् यदि पठन्ति भवन्तः, तत्र एकं दृष्टान्तं, तत्र एकः दृष्टान्तः तत्र निरूपितो वर्तते। बृहस्पतिः इन्द्राय शब्दपारायणं प्रोवाच इति एकम् आख्यानं तत्र आयाति। तत्र किमुच्यते चेत् तत्र इन्द्रः शब्दज्ञानं करणीयं मया इति कृत्वा बृहस्पतिं गच्छति। बृहस्पतेः पार्श्वं गत्वा तत्र बृहस्पतिं प्रार्थयति, मां शब्दपारायणं कुर्वन्तु, अहं शब्दान् ज्ञातुमिच्छामि इति मम जिज्ञासा अस्ति इति प्रार्थयति। तां प्रार्थनाम् अनुसृत्य बृहस्पतिः शब्दपारायणं करोति। एते शब्दाः साधवाः सन्ति इति पारायणं करोति। एवं कुर्वता बृहस्पतिना तत्र किं जातम्, इन्द्रेणापि अध्ययनं कृतं, बृहस्पतिना प्रवचनं कृतं, परन्तु तत्र इन्द्रस्य आयुः, मनुष्याणाम् आयुः यदस्ति तदपेक्षया इन्द्रस्य आयोः कालः महान् कालः, आयुः तद् व्यतीतः। तदनन्तरं पुनः शतवर्षाणि तावत् दैवं वर्षं तत्र अनुग्रहरूपेण दत्तं, पुनः शब्दपारायणम् अनुवर्तितम्। एवं कृत्वा बहवः संवत्सराः तावत् व्यतीताः। तथापि तत्र शब्दानाम् अन्तं न जगाम बृहस्पतिः। बृहस्पतिसदृशः अध्यापकः, इन्द्रसदृशः छात्रः, तैरपि तावत् शब्दस्य अन्तं नावगतं। तर्हि अस्माकं का गतिः इति कृत्वा तत्र भाष्ये एकम् आख्यानम् अस्ति। एवं पश्यामश्चेत् शब्दानाम् अनुशासनं क्रियते, तर्हि शब्दाः अनन्ताः सन्ति, तेषां सर्वेषाम् अनुशासनं नैव शक्यते कर्तुं। कथम् अनुशासनं करोति भवान्? यदि इन्द्रादयः एव तत्र असमर्थाः चेत् अस्मादृशाः अत्यन्तं न्यूनशक्तिमन्तः वयं, अस्माकं का गतिः तर्हि इति कथम् अनुशासनम् इत्यस्य अभिप्रायः। अस्तु, तर्हि शब्दानाम् अनुशासनम्, अपशब्दानामपि अनुशासनं करणीयं। शब्दाः, एते शब्दाः, अन्ये अपशब्दाः, अन्येके अपशब्दाः, शब्दानामेव आनन्त्ये सति अपशब्दानामपि इतोपि आनन्त्यं स्यात्। तर्हि अपशब्दानामपि पाठः नैव शक्यते कर्तुम्। अस्तु, तर्हि उभयरूपं पाठं चेत् तत्तु सर्वथा असमर्थं, सर्वथा असम्बद्धं भवति। एवं चेत् शब्दानाम् अनुशासनं नैव शक्यते कर्तुं, तद् भवान् कथं यतते?
अस्मिन् कार्ये कथं भवान् एतत् यत्र कथं कृत्वा अनुशासनं करोति भवान् इति कृत्वा कथम् अनुशासनम् इति पृष्टम्। अत्र वृत्तिकारस्तावत् भाष्यस्य पङ्क्तिमेव अत्र अनुवर्तयति, तदेव वाक्यमत्र उद्धरति, कथम् अनुशासनम् इति भाष्ये पृष्टमिदं, कथं कृत्वा अनुशासनम् इति तस्य समाधानमपि वदति। तद् एतत् अत्र पश्यामः, शब्दानुशासनम् इत्युच्यते। अत्र शब्दानुशासनस्य प्राधान्यात् अनुशासनप्रकारः विवक्षितः। त्रिप्रकारकं शब्दानुशासनं भवति, शब्द अपशब्द उभयभेदेन, अथवा शब्दानाम् अनुशासनं करणीयम्, अथवा अपशब्दानाम् एतेषां सर्वेषाम् अपशब्दानां संग्रहं कृत्वा एतेभ्यः अन्यः यः शब्दः वर्तते सः साधुशब्दः इति कृत्वा वा, अथवा उभयभेदेन उभयरूपाणां शब्दानां तावत् पाठः करणीयः, अयं शब्दः साधु अयं शब्दः असाधुः इति। एवं च अन्योपि एकः विचारः अत्र चर्चितः, किमिति चेत् नित्यशब्दः कार्यशब्दः इति शब्दानां दैविध्यं भाष्यादिषु उक्तमस्ति। किं तत् इति चेत् अयं शब्दः यः उच्चार्यते स शब्दः कार्यशब्दः इति सिद्धान्तितः। यः शब्दः ध्वन्यात्मकः उच्चारणरूपो भवति, यः कर्णशुष्कुली मध्ये आपतति स ध्वनिरूपः शब्दः कार्यशब्दः। यः नित्यशब्दः इति कश्चन वर्तते स्फुटरूपात्मकः, अर्थ बुद्धौ प्रतिभासते सः, स शब्दस्तावत् नित्यशब्दः। तादृशानां शब्दानां कथम् अनुशासनं कर्तुं शक्यते भवता? नित्यशब्दानां तावत् अनुशासनं नैव शक्यते, कार्यशब्दानां तावत् अनित्यत्वात् तेषाम् अनुशासनमपि नैव शक्यते कर्तुं। कथं कृत्वा अनुशासनं करोति? सर्वथा दुष्करं भवता स्वीकृतं, दुष्करं कार्यं भवता स्वीकृतं। शब्दानुशासनं तावत् शब्दविषयकम् अनुशासनं सर्वथा न शक्यते इति मनसि निधाय कथम् अनुशासनम् इति पृच्छति। शिष्टानां शब्दानां प्रतिपत्तये तेषां प्रतिपदपाठः क्रियते वा उत अन्येन उपायेन अनुशिष्यन्ते वा शब्दाः इति विषये कथम् अनुशासनम् इति वदति। तदनन्तरं तस्य समाधानं वदति। प्रकृत्यादिविभागकल्पनया सामान्यविशेषवता लक्षणेन। कथम् अनुशासनं? प्रकृत्यादिविभागकल्पनया सामान्यविशेषवता लक्षणेन। प्रकृति प्रत्यय विभाग, प्रकृत्यादि आदिशब्देन प्रत्यय आगम विकारादि सर्वेषां ग्रहणं कर्तव्यम्। यत् पदं प्रत्ययात् पूर्वं प्रयुज्यते तस्य पदस्य प्रकृतिः इति संज्ञा। प्रकृतेरनन्तरं यद् उच्चार्यते तस्य प्रत्ययः इति संज्ञा क्रियते। यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेऽङ्गम् इति कृत्वा प्रकृतेः अङ्गं, यस्मात् प्रत्ययविधिः तदादि प्रत्यये पूर्वस्य प्रकृतेः अङ्गम् इति संज्ञा अपि कृतं। तादृशात् प्रकृतेः परं यदुच्चार्यते तस्य प्रत्ययः परश्च इत्यपि भवद्भिः दृष्टमेव, श्रुतमपि पूर्वम्। एवं प्रकृति प्रत्यय एतेषां विभागकल्पनया सामान्यविशेषवता लक्षणेन अत्र अनुशासनं क्रियते। लक्षणं साधनम् अस्य अस्ति। लक्षणरूपं साधनम् अस्माभिः स्वीकृतं। लक्षणम् इत्युक्ते सूत्रं। सूत्रं साधनरूपं तिष्ठति। तच्च सूत्रं कीदृशमस्ति? सामान्यरूपं विशेषरूपं च। क्वचित् सूत्रं सामान्यसूत्रं भवति, क्वचित् च सूत्रं विशेषसूत्रं भवति। एवं सामान्यविशेषसूत्रेण अथवा सूत्रैः प्रकृत्यादिविभागकल्पना अस्ति इति कारणेन अस्माभिः शब्दानाम् अनुशासनं क्रियते। इत्युक्ते अत्र कल्पना काचित् क्रियते। शब्दाः नित्याः सन्ति, परन्तु अत्र एका कल्पना क्रियते। का सा कल्पना? अयं भागः प्रकृतिः, अयम् अपरो भागः प्रत्ययः, मध्ये कश्चन विकारः, एवं रूपः काचित् कल्पना क्रियते बुद्धौ। शब्दे नास्ति तथा कल्पना। शब्दस्तु अखण्डः एव भवति। गच्छति इति एकं पदं। गच्छति इति अस्य पदस्य गम् इति धातुः इति यदस्ति स गम् इति कल्पितः कश्चित्। ति इति प्रत्ययो भागः इति कल्पितः एव। गम् इति धातोः गच्छ इति रूपं भवति। तदनन्तरं ति इति प्रत्ययस्य एकत्वम् अर्थः, कर्ता इत्यपि अर्थः, एतत् सर्वं यदस्ति तत् सर्वं कल्पितं शास्त्रकृता। शास्त्रं कुर्वता आचार्येण एतत् सर्वं परिकल्पितम्। एवं बुद्धौ प्रविभागं कृत्वा अत्र पूर्वभागः प्रकृतिः,
अपरो भागः अथवा उत्तरभागः प्रत्ययः इति एवं रूपेण कल्पनां कृत्वा कल्पना अस्ति इति कारणेन तद्विषये सूत्राणि रचित्वा अनुशासनं करोति। एवं च प्रकृत्यादिविभागकल्पना इति कारणेन इति हेतोः सामान्यविशेषवत्ता साधनेन लक्षणेन अनुशासनं क्रियते। अवगतं वा? प्रकृत्यादिविभागकल्पनां कृत्वा अत्र मनसि इदम् अवधेयं, शब्दानां अनुशासनम् इति यदस्ति तत्र एकस्य शब्दस्य विभागकल्पना यदस्ति तत् शास्त्रकृता कल्पितं, सिद्धान्तं नास्ति। गच्छति इति एकं समस्तम् एकं सम्पूर्णं पदं, तस्य विभागः यत् क्रियते, अथवा पठति इत्यत्र पठ इति धातुः, अ इति विकरणप्रत्ययः, ति इति प्रत्ययः कर्तृवाचकः, लट्लकारद्योतनं द्योतकः प्रत्ययः इति पठ अति इति यद् योऽयं विभागः अस्माभिः पठ्यते शास्त्राध्ययन संदर्भे, तत्र पठ अति पठति इति योऽयं विभागः स शास्त्रकारेण कल्पितः। एतत् वास्तवं नास्ति, परन्तु तद् ईदृशं कल्पितम् अस्ति यत् वास्तवमिव भवति, वास्तवमिव दृश्यते, इदमेव वास्तवं स्यात् इति एवं निश्चेतुं शक्नुमः। परन्तु तथा नास्ति, शास्त्रकृता कल्पितमस्ति। पठ अ इति युक्तस्यापि प्रकृति युक्तस्य पठ अ इति एतद्वयस्य प्रकृतिः अवशिष्टस्य ति इति भागस्य प्रत्ययः इत्यपि कर्तुं शक्यते। तादृशस्य अनुशासनं यदि चेत् कुर्वन्ति चेत् शास्त्रकाराः तथापि कर्तुं शक्यते। अतः एव अस्माभिः इतिहासपठनसन्दर्भे अस्य ग्रन्थस्य प्रारम्भे तावत् इतिहासस्य पठनं कृतम् अस्माभिः। तत्रापि बहवः तादृशाः वैयाकरणाः सम्भवन् ये स्वकीयरीत्या सूत्राणि रचितवन्तः। तत्र तेषां कल्पना आसीत् का इति चेत् अन्य पाणिनेयसदृशा एव काचित् अन्या तावत् तैः अवलम्बिता एका प्रणालिः, तामनुसृत्य तत्र सूत्राणि रचितवन्तः। अत्रापि किं करोति सूत्रकारः इति चेत् सूत्रकारः एकां विशिष्टां कल्पनां करोति। अत्र प्रकृतिप्रत्ययविभागं कल्पयित्वा मया एवं शब्दानाम् अनुशासनं करणीयम्, एवम् अनुशासनं कृतं चेत् शब्दाः सम्यक् परिगृहीताः भवन्ति, साधुशब्दाः परिगृहीताः भवन्ति, अपशब्दाश्च हापिताः भवन्ति इति कृत्वा मनसि एकां कल्पनां करोति। कल्पनां कृत्वा तत्र पूर्वभागः अपरोभागः इति एवं कल्पनां कृत्वा सूत्राणि रचयति। सूत्ररचनसन्दर्भे विशेषसूत्रमेकं रचयति, तदनन्तरं तस्य सामान्यसूत्रं रचयित्वा तदनन्तरं विशेषसूत्रं तस्य अपवादरूपं किञ्चिदपि एवं रचनां कृत्वा अनुशासनं करोति। एवं च प्रकृत्यादिविभागकल्पना अस्ति इति कारणेन मनसि मया एवम् अनुशासनं करणीयम् इति अस्ति इति कारणेन सामान्यविशेषवता लक्षणेन अनुशासनं करोति। कथम् अनुशासनं? सामान्यविशेषवता अनुशासनं। सामान्यविशेषवता इत्यत्र तृतीयाविभक्तिः कस्मिन् कारके वर्तते इति चेत् करणकारके वर्तते। सामान्यविशेषवता साधनेन लक्षणेन अनुशासनं क्रियते। तत्र हेतुभूतं कारणं किम् इति चेत् प्रकृत्यादिविभागकल्पना अस्ति इति हेतोः। प्रकृति प्रत्यय इति विभागकल्पना मम मनसि अस्ति इति कारणेन मया किं क्रियते? सामान्यविशेषवता लक्षणेन साधनेन अनुशासनं क्रियते इति सूत्रकारस्य अभिप्रायः। सूत्रकारं पृच्छति कथम् अनुशासनम् इति चेत् सूत्रकारस्य इदं वाक्यं भवति, प्रकृत्यादिविभागकल्पनया सामान्यविशेषवता लक्षणेन। अस्माभिः अत्र प्रकृत्यादिविभागकल्पनया इत्यत्र तृतीयाविभक्तिः हेतौ वर्तते, सामान्यविशेषवता इत्यत्र तृतीयाविभक्तिः करणे कारके साधने अर्थे वर्तते। एतत् पृथक् पृथक् अस्माभिः एतद् अवधेयम्। सामान्यविशेषवता अस्ति, सामान्यविशेषो अस्य अस्ति। क्षम्यतां, प्रत्ययात् पूर्वं क्रियते इति प्रकृतिः आदिशब्देन प्रत्यय विकार आगमानां संग्रहणं, तेषां विभागः इत्यस्य को अर्थः? असंकीर्णरूपता। संकीर्णः इत्युक्ते काम्प्लेक्स् रूपः भवति, असंकीर्णः इत्यस्य को अर्थः? काम्प्लेक्स् यद् नास्ति, सिम्प्लिफैड् यदस्ति रूपं तद् तस्य कल्पना, अवयवकल्पिका बुद्धिः, तया हेतुभूतया शब्दानाम् अनुशासनं क्रियते। सामान्यविशेषो अस्य अस्ति इति सामान्यविशेषवत्, तेन सामान्यविशेषवता। तत्र प्रकृत्यादि इति वाक्ये, प्रकृत्यादिविभागकल्पनया इत्यत्र वाक्ये हेतौ तृतीया, हेतुकारके तृतीया विभक्तिः भवति। सामान्यविशेषवता लक्षणेन इति
करणे कारके तृतीया विभक्ति इति साधनेन सामान्यलक्षण विशेषवता सूत्रेण तावत् लक्षणेन इति कारणेन साधनेन प्रकृत्यादिविभागकल्पना अस्ति इति हेतौ अनुशासनं शब्दानाम् अनुशासनं क्रियते इति वृत्तिकारस्य आशयः। अवगतं वा? अवगतं वा? महोदय, हा, कार्यशब्दः नित्यशब्दः किञ्चित् वक्तुं शक्यते वा? हा, कार्यशब्दः नित्यशब्दः। कार्यशब्दः कः इति चेत् यः उच्चार्यरूपो भवति। शब्दः कः? शब्द इत्युक्ते कः? बुद्धौ यस्य उच्चारणेन अर्थस्य प्रतिभानं भवति स शब्दः। यः उच्चारितो भवति सः कः इति चेत् तत् ध्वनिरूपः। ध्वनिरूपः उच्चार्यते, बुद्धौ कश्चन अर्थस्य प्रतिभानं भवति। कस्यचित् अर्थस्य प्रतिभानं बुद्धौ भवति। मुखात् यस्य कस्यचित् मुखात् ध्वनेः उच्चारणं भवति। ध्वनिः उच्चार्यते चेत् बुद्धौ भासं भवति कस्यचित् पदार्थस्य। यः उच्चारितः भवति शब्दः स कार्यशब्दः। स उच्चारणमस्ति, तस्य उत्पत्तिर्भवति, तदनन्तरं कर्णशुष्कुली मध्ये आगत्य तत् विनश्यति। अतः सः कार्यः शब्दः। बुद्धौ यत् प्रतिभासते खलु अर्थः, बुद्धौ अपि एकः अर्थः तावत् नित्यं तिष्ठति। उदाहरणार्थं यदि अहं वदामि पठामि इति शब्दं वदामि अहं, पठामि इति शब्दस्य उच्चारणं यदा क्रियते तस्मात् पूर्वमपि, उच्चारणात् पूर्वमपि मम मनसि पठामि इति पदस्य इति शब्दस्य तावत् स्फोरणं भवति बुद्धौ। पठामि इति इमं शब्दम् उच्चारयामि इति मनसि एकवारं सङ्कल्पः भवति, तदनन्तरं पठामि इति ध्वनेः उच्चारणं भवति। बुद्धौ यत् पठामि इति पदम् आगतं खलु, स नित्यशब्दः। स शब्दः उच्चारणे अनुच्चारणे वा भवतु, तत्र बुद्धौ तिष्ठत्येव। अवगतं वा? आं महोदय, अवगतम्। अवगतं वा? अस्तु, ईदृशानां बुद्धौ स्थितानां शब्दानां कथम् अन्वाख्यानं भवान् करोति इति प्रष्टुः आशयः। बुद्धौ स्थितानाम् अर्थानां कथम् अन्वाख्यानं कर्तुं शक्यते? असम्भवः खलु। अतः कथम् अनुशासनं? यदि नित्यः शब्दः तर्हि कथम् अनुशासनं? यदि ध्वनिरूपः कार्यशब्दः तेषाम् अनुशासनं चेत् करोति, तदपि अशक्यः। कुतः इति चेत् तेषु शब्देषु साधुशब्दाः अपि सन्ति, अपशब्दाः अपि सन्ति। एतेषाम् उभयानां तावत् न शक्यते अनन्तत्वात्, तेषाम् आनन्त्यात् साधुशब्दानामपि अन्वाख्यानं नैव शक्यते कर्तुम्, अपशब्दानामपि अन्वाख्यानं नैव शक्यते कर्तुम्। एवं च सर्वथा भवद्भिः यत् कार्यं स्वीकृतं शब्दानुशासनं करणीयम् इति तत्तु सर्वथा असिद्धम् इति कृत्वा तत्र पृष्टुः आशयः। कार्यशब्दः नित्यशब्दः इति विषयम् अधिकृत्य शब्दापशब्दयोर्विवेचनं च कृत्वा कथम् अनुशासनम् इति पृष्टे सति एवं करोति। शब्दानाम् अनुशासनं तु मया क्रियते एव। कथं क्रियते? तत्र प्रकृत्यादिविभागं कल्पयित्वा क्रियते। प्रकृत्यादिविभागं कल्पयामि, प्रकृति प्रत्यय आगम विकार इत्यादीन् कल्पयित्वा शब्देषु एवं कृते चेत् शब्दस्य गतिर्भवति। उदाहरणार्थम् अन्यदेकं वदामि। पठनं, गमनं, हसनं, भोजनं, खादनम् इति एतत् सर्वान् शब्दान् दृष्ट्वा अनम् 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 इति अन्ते अस्ति। पठ लिख गम् इत्यादीनां व्यत्यासः भवति। अनम् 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 इति तु अस्ति एव सर्वेषां, गमनं पठनं लिखनम् इत्यत्र। सो एवं स्थिते ओहो अनम् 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 इति सर्वत्र अस्ति। अत्र पूर्वभागः तावत् परिवर्तते। पठ अनं, लिख अनं, पा अनम्, एवं कृत्वा ओहो इति एते सर्वे तावत् व्यत्यस्ताः भवन्ति। अत्र तावत् अनमनम् इति तु स्थितमेव अस्ति इति कृत्वा तर्हि किं करोति? एवं विभागं कुर्मः। अयं भागः प्रत्ययभागः, पूर्वभागः तावत् धातुरूपः, अयं प्रकृतिभागः इति कृत्वा कल्पनां कुर्मः। तदनन्तरम् अनुशासनं कर्तुं शक्यते। तादृशानां
तावत् एकं सामान्यं लक्षणम् एकं विशेषं लक्षणं च कृत्वा रचयित्वा तेषाम् ईदृशस्य ईदृशायाः कल्पनायाः व्याख्यानं कृत्वा ओ एवमेवं करणीयम् एवं कृते सति शब्दानां ज्ञानं भवति साधुशब्दानां ज्ञानं भवति अपशब्दानां निरसनं च भवति इति सामान्यविशेषवता साधनेन लक्षणेन प्रकृत्यादिविभागकल्पना अस्ति इति कारणेन शब्दानाम् अनुशासनं करोति। अवगतं वा? धन्यवादः। अवगतं, धन्यवादः। धन्यवादः धन्यवादः। इदानीं प्रत्याहारप्रकरणम् आरभते। एतत् प्रारभामहे वा अथवा अत्र समापयामः वा? यतोहि अत्र प्रारम्भः क्रियते चेत् मध्ये स्थातव्यं भवति। क्षम्यतां, प्रारम्भं कुर्मः वा अस्य अनुवर्तनं कुर्मः वा प्रत्याहारप्रकरणम् अथवा अग्रिमकक्षायां पठामः? अग्रिमकक्षायामेव पठामः। अग्रिमकक्षायां भवतु भवतु तर्हि। तत्र उत्सवः अपि वर्तते, श्रीगणेशोत्सवः, गौरीगणेशोत्सवः अपि वर्तते, तस्य सिद्धता अपि करणीया भवति। भवतु नाम तदपि अग्रिम वितिन् 10 मिनिट्स् तत् कट् अपि भवति खलु, वीडियो कट् भवति। तदपि अस्ति, तदपि भवतु भवतु तर्हि अग्रिमकक्षायां पश्यामः एतत् सर्वं। अस्तु, मिलामः। सर्वेभ्यः राम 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 राम। धन्यवादाः धन्यवादाः।